यो वः शिवतमो रसः तस्य भाजयते हरः उशतीरिव मातरः तस्मा अरङ्गमानो यस्य क्षयाय जिन्वथ आपोजन यथा जनः श्रीमहाकालिकादेव्यै नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानानन्तरं शुद्धाचमनीयं समर्पयामि। ॐ अभिवस्त्रा सुवसनां यर्षाविधेनुस्सुदुघा पूयमानः अभिचन्द्राभर्तवेनो हिरण्याभ्यश्वा रथिनो देवसोम। श्रीमहाकालिकादेव्यै नमः। वस्त्रार्थम् अक्षतां समर्पयामि। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेरत्सहजं पुरस्तात् आयुष्यमग्रं प्रतिमन्तु शुद्धै यज्ञोपवीतं बलमस्तु तेजः। श्रीमहाकालिकादेव्यै नमः। यज्ञोपवीतार्थम् अक्षतां समर्पयामि। ॐ गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपवै श्रियम्। ॐ सर्व